శ్రీమాత్రే నమః. మూకపంచశతి 4వ శతకం కటాక్ష శతకంలోని 41వ శ్లోకం నుండి 50వ శ్లోకం వరకు. కామాక్షి సంతతమసౌ హరినీలరత్నా स्तम्भे कटाक्षरुचिपुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैर्मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्त चित्रम्। कामाक्षि कार्ष्ण्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहमनं जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति। मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणाहरिणेक्षणायाः। कामाक्षि तावककटाक्षमहेन्द्रनीला सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सवतरङ्गितदीपमाला। मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्मतिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण। प्रेमापगापयसि मज्जनमारचय्या युक्तस्मितांशुकृतभस्मविलेपनश्रीः कामाक्षि कुण्डलमणिद्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः। कैवल्यदाय करुणारसकिङ्कराय कामाक्षि कन्दलितविभ्रमशङ्कराय आलोकनाय तव भक्तवशङ्कराय मातर्नमोऽस्तु परतन्त्रिकशङ्कराय। साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालीकृततोरणमाल्यशोभे कामेश्वरि प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः। मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमनामदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरादभिसारिके वा। व्रीडानुवृत्तिरमणीकृतसाहचर्या शैवालिताङ्गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं पदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय।